अथ श्रीशिवकृत् दुर्गास्तोत्रम् रक्ष महादेवी दुर्गे दुर्गतिनाशिनी मां भक्तमनुरक्तं च शत्रुग्रस्तं कृपामयि विष्णुमाये महाभागे नारायणी सनातनी ब्रह्मस्वरूपे परमे नित्यानन्दस्वरूपिणी त्वं च ब्रह्मादिदेवानामम्बिके जगदम्बिके त्वं साकारे च गुणतो निराकारे च निर्गुणात् मायया पुरुषत्वं च मायया प्रकृतिः स्वयं तयोः परं ब्रह्मपरं त्वं भीभर्षि सनातनी वेदानां जननीत्वं च सावित्री च परात्परा वैकुण्ठे च महालक्ष्मी सर्वसम्पत्स्वरूपिणी मध्यलक्ष्मीश्च क्षीरो रे शेषशायिनः स्वर्गेषु स्वर्गलक्ष्मीस्त्वं राजलक्ष्मीश्च भूतले नागादिलक्ष्मीः पातले गृहेषु गृहदेवता सर्वसस्यस्वरूपा त्वं सर्वैश्वर्यविधायिनी रागाधीष्टातृदेवीत्वं ब्रह्मणश्च सरस्वती प्राणानामधिदेवीत्वं कृष्णस्य परमात्मनः गोलोके च स्वयं राधा श्रीकृष्णसैव वक्षसि गोलोकाधिष्ठाता देवी वृन्दावनवने वने, वने। श्रीरासमण्डले रम्या वृन्दावनविनोदिनी शतशृङ्गाधिदेवी त्वं नाम्ना च दक्षकन्या कुत्र कल्पे कुत्र कल्पे च शैलजा देवमातादितिस्त्वं च सर्वधारावसुन्धरा त्वमेव गङ्गा तुलसी त्वं च स्वाहा स्वधा सती त्वदं शां शां शकलया सर्वदेवाधियोषितः स्त्रीरूपं चापि पुरुषं देवी त्वं च नपुंसकं वृक्षाणां वृक्षरूपा त्वं सृष्टो चाङ्कुररूपिणी वह्नौ च दाहिकाशक्तिर्जले शैत्यस्वरूपिणि सूर्ये तेजस्वरूपा च प्रभारूपा च सन्ततं गन्धरूपा च च आकाशे शब्दरूपिणी शोभास्वरूपा चन्द्रे च पद्मसङ्घे च निश्चितम् सृष्टौ सृष्टिस्वरूपा च पालने परिपालिका महामारी च संहारे जले च जलरूपिणी क्षुत्वं दयात्वं निद्रात्वं तृष्णात्वं बुद्धिरूपिणी तुष्टित्वं च पिपुष्टित्वं श्रद्धात्वं च क्षमा स्वयं शान्तिस्त्वं च स्वयं भ्रान्ति कान्तिस्त्वं कीर्तिरेव च लज्जात्वं च तथा माया भुक्तिमुक्तिस्वरूपिणि सर्वशक्तिस्वरूपात्वं सर्वसम्पत्प्रदायिनि वेदे निर्वचनीया त्वं त्वां न जानाति कश्चन सहस्रवक्त्रस्त्वां स्तोतुं न शक्तः सुरेश्वरी वेदाः न शक्ताः को विद्वान् न च शक्ता सरस्वती स्वयं विधाता शक्तो न न च विष्णुसनातनः किं स्तौमि पञ्चवक्त्रेण रणत्रस्तो महेश्वरी कृपां कुरु महामाये मम शत्रुक्षयं कुरु इति शिवकृतम् दुर्गास्तोत्रं सम्पूर्णम्